अयि भो सरसिकश्रोतारः, अस्य उत्साहोल्लासपरिपूर्णस्य कार्तिकमासस्य नवम्यां तिथौ भवतां समेषां स्नेहसम्बलितानां श्रोतॄणां हार्दं स्वागतं विदधाति संस्कृतसाप्ताहिक्याः अस्याङ्कस्य उद्घोषकः कृष्णप्रसादः। भवन्तः सर्वे जानन्ति एव, आकाशवाण्याः संस्कृतासिक्तेऽस्मिन् वाचिकाङ्के वयं वैश्विकवार्ताभिः समं संस्कृतजगति परिचाल्यमानाभिः गतिविधिभिः सह एकस्य संस्कृतविदुषः साक्षात्कारमपि शृणुमः। तदादौ कार्यक्रमस्यास्य शुभारम्भः सुभाषितश्रवणेन वयं कुर्मः। सुमधुरकण्ठेन सारगर्भितं सुभाषितवचनं श्रावयति कुमारी निधि झा। आयुषः क्षण एकोऽपि सर्वरत्नैर्न लभ्यते, नीयते तद्वृथा येन प्रमादः सुमहानहो। अर्थात सब रत्न देने पर भी जीवन का एक क्षण भी वापस नहीं मिलता। ऐसे जीवन के क्षण जो निरर्थक ही खर्च कर रहे हैं, वे कितनी बड़ी गलती कर रहे हैं। अहो निधि झा, साधुवादाः समर्प्यन्ते भवत्यै। सम्प्रति प्रसंगेति प्रकरणे स्वमाधुर्य स्वरसम्बलितः संगीतज्ञानसंयुक्तः श्री नरेन्द्र दत्त सेमवालः प्रस्तौति प्रसङ्गमेकम्। कृपया एकाग्रचित्तेन रसास्वादनं कुर्वन्तु भवन्तः प्रसङ्गस्यास्य। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम्, सद्रत्नवन्मकरकुण्डलहारभूषाम्, दिव्यायुधोर्जितसुनीलसहस्रहस्ताम्, रक्तोत्पलाभचरणाम्, भवतीं परेशाम्। प्रातर्नमामि महिषा सुरचण्डमुण्डा, शुम्भासुरप्रमुखदैत्यविनाशदक्षाम्, ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम्, चण्डीं समस्तसुरमूर्तिमनेकरूपाम्। साधु साधु साधु, भूयांशः साधुवादाः श्रीमते नरेन्द्राय। अये कर्णपटवः श्रोतारः, सम्प्रति अहं नयामि कार्यक्रममिमं तत्र यत्र प्रतीक्षारतास्ति डॉक्टर सुषमा कुमारी, या हि अस्मान् श्रावयिष्यति आसप्ताहं घटिताः वार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना अमेरिकायाः राष्ट्रपतये डोनाल्ड ट्रम्पाय तस्मै विजयाय शुभाशयाः प्रदत्ताः। प्रोक्तञ्च यत् पुनः सम्भूय कार्याचरणाय समुत्सुको विद्यते। गृहमन्त्रिणा अमितशाहेन प्रतिपादितं यत् मोदी प्रशासनं भारतदेशम् आतंकवादतः मुक्त आतंकवादं च कदापि सह्यकरणनीतिं प्रति संकल्पबद्धं वर्तते। प्रशासनेन भणितं यत् सैटेलाइट कम्युनिकेशन सेटकॉम जंगम दूरभाष अन्तर्जालेन समं प्रतिस्पर्धा नैव करिष्यति, अपितु तस्य पूरकं भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुवर्या गोवा प्रदेशे नौसेनायाः डे एट सी इत्यस्मिन् कार्यक्रमे भागं गृहीतवती। रेलवे प्रशासनेन विगत 36 दिवसेषु 4,400 विशिष्ट रेलयानानां सञ्चालनं सहैव 60,00,000 जनेभ्यः सेवाः प्रदत्ताः। गोवा प्रदेशे वर्षेऽस्मिन् भारतीय अन्ताराष्ट्रिय चलच्चित्र समारोहं समेत्य नवेम्बर मासस्य 24 तारिकां यावत् चलच्चित्र आपणस्य 18तमस्य संस्करणस्य आयोजनं भविष्यति। सुषमा महोदया, भवत्यै अर्पयामि धन्यवादाः।
कार्यक्रमस्यास्य प्रमुखोपक्रमः भवति ज्ञानविज्ञानाख्यः प्रभागः, यत्र संस्कृतजगतः सुविख्यातः स्वनामधन्यः विद्वान् अस्माकं ज्ञानमञ्जुषां स्वानुभूतिभिः ज्ञानगाम्भीर्येण च प्रपूरयति। साक्षात्कारमिमं प्रस्तौति अस्मत्सहकर्मी मित्रं श्री पुनीतत्रिपाठिवर्यः। आगच्छन्तु भवन्तः, श्रोष्यामः, ज्ञास्यामश्च कः अस्ति विद्वान् किञ्च वदतीति। नमो नमः श्रोतारः। अद्य अस्माभिः साकम् अस्मिन् ज्ञानविज्ञान इत्याख्ये साक्षात्कार प्रभागे उपस्थितः वर्तते तिरुपतिस्थे श्री वेंकटेश्वर वैदिक विश्वविद्यालये अध्यापनरतः सहायकाचार्यः श्रीमान् डॉक्टर गोविन्दाधिकारी महोदयः। महोदय, सर्वप्रथमं स्वागतमस्ति भवतः अस्मिन् संस्कृत साप्ताहिकीति कार्यक्रमे। श्रीगुरुभ्यो नमः। हरिः ओम्। ओङ्कारः प्रौढमूलः क्रमपदसहितश्छन्दविस्तीर्णशाखः ऋक्पत्रः सामपुष्पो यजुरधिकफलोऽथर्वगन्धं दधानः यज्ञच्छाया समेतो द्विजमधुपगणैः सेव्यमानः प्रभाते सायं मध्ये त्रिसन्ध्यं सुचरितचरितः पातु नो वेदवृक्षः। नमो नमः। अहं डॉक्टर गोविंद प्रसादोधिकारी। सर्वप्रथमं मत्पक्षतो भवतेरैकाः धन्यवादाः विलसन्तु तमा। भवद्भिरहं दिल्लीस्थायाम् आकाशवाण्याम् आहूतः, तत्र महान् प्रमोदः। एतन्माध्यमेन सर्वेऽपि श्रोतारो वेदविषयिणीं चर्चां श्रोष्यन्ति। महोदय, अहं ज्ञातुमिच्छामि यत् किं वेदाध्ययनं सर्वेषां कृते आवश्यकं वर्तते अथवा केचन जनाः एव ज्ञानमिदम् अर्जयितुं शक्नुवन्ति। भवद्भिः वर्तमानकालं तद्गतां परिस्थितिं परिलक्ष्य प्रश्नः उपस्थापितः। प्रश्नो अयम् अत्यन्तं समुचितः। प्रसंगे अस्मिन् अहम् अभिधातुमिच्छामि यत् भवद्भिरुक्तं ज्ञानमिदम् इति। तत्र तावद् ज्ञानम् एव वेदः, किंबा वेदो नाम ज्ञानम्। व्याकरणानुसारेण विद्ज्ञाने धातुतो वेदपदं निष्पद्यते। तत्र तावद् न हि ज्ञानं परिसीमितम्। समेऽपि जिज्ञासवो ज्ञानस्याधिकारिणः। तत्र वैदिकज्ञानार्जनाय न कोऽपि निषिद्धः। अतः सर्वेऽपि वैदिकज्ञानम् अधिगन्तुं शक्नुवन्ति। यतोहि वेदस्तावत् साक्षात् नारायणस्य श्वासप्रश्वासभूतः परमपवित्रः। उक्तश्च वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुमः। भवान् शुक्लयजुर्वेदस्य अध्यापकः। यथा वयं जानीमः यत् सर्वेषां वेदानाम् एकैकं शिक्षाग्रन्थम् अपि वर्तते। तत्र शुक्लयजुर्वेदस्य शिक्षाग्रन्थे अर्थात् याज्ञवल्क्य शिक्षानुसारि वेदाध्ययनोत्सुकाः छात्राः कीदृशाः भवेयुः इत्यस्मिन् विषये कृपया प्रकाशं पातयन्तु। भवद्भिः समुपस्थापितो अयं च प्रश्नो महत्वाधायकः। यतोहि वेदस्य छन्दः कल्पो ज्योतिषं निरुक्तं शिक्षा व्याकरणम् इति षडङ्गानि प्रसिद्धानि। एतेषु षट्सु अङ्गेषु शिक्षा प्रामाख्यं भजते। शिक्षा नाम स्वरवर्णाद्युच्चारणप्रकारो यत्र शिक्ष्यते उपदिश्यते सा शिक्षा। एतन्नाम यत्र स्वरवर्णाद्युच्चारणप्रकारो निर्दिश्यते किंबा उपदिश्यते सा शिक्षा। वस्तुतस्तु वेदाध्ययनं नाम आचार्योच्चारणपूर्वकम् अनुच्चारणम् इति। प्रथमं तावद् आचार्यो मन्त्रान् उच्चारयति, शिष्याश्च तदेवान् अनुकुर्वन्ति। तदेव अध्ययनं किंबा वेदाध्ययनं। यदा यावत् शिष्यः तन्मन्त्राणां शुद्धोच्चारणे न समर्थो भवति तदा यावत् सम्यक् अभ्यस्यते। वेदमन्त्राणां सम्यग् उच्चारणार्थम् अपि षडङ्गेषु शिक्षायाः प्राधान्यं वरीवर्ति।
तैत्तरीयोपनिषदि शिक्षायाः षडङ्गानि उक्तानि। स्वरः, वर्णः, मात्रा, बलम्, साम, सन्तानः इति। अर्थात् स्वरा उदात्त अनुदात्त स्वरिताः, अकार ककारादयो वर्णाः, ह्रस्व दीर्घ प्लुताः मात्राः वर्णोच्चारणस्थानादीनि बलत्वेन व्यवह्रियन्ते। वर्णानां शुद्धोच्चारणं साम, सन्तानश्च वर्णानां सन्निधिरिति। एतावता वेदाध्ययने शिक्षायाः अनितरसाधारणं वैशिष्ट्यं वरीवर्ति। समेषां वेदानां पृथक् पृथक् शिक्षाग्रन्थाः सन्ति। तत्र प्रमुखशिक्षाग्रन्थाश्च इमे ऋग्वेदस्य पाणिनीयशिक्षा, शुक्लयजुर्वेदस्य याज्ञवल्क्यशिक्षा, कृष्णयजुर्वेदस्य व्यासशिक्षा, सामवेदस्य नारदीयशिक्षा, अथर्ववेदस्य माण्डूकीशिक्षा इति। भवद्भिः पृष्टं यद् याज्ञवल्क्यशिक्षानुसारे वेदाध्ययनोत्सुकाः छात्राः कीदृशाः भवेयुरिति। असौ अपि प्रश्नः महत्त्वपूर्णो विद्यते। अत्र उच्यते यत् शुश्रूषारहिता विद्या अपि मेधा गुणैर्युता बन्धेव युवती तस्य न विद्या फलिनी भवेत्। एतन्नाम छात्रैः गुरुसेवापूर्वकम् एव विद्याध्ययनं विधेयम्। प्रसङ्गेऽस्मिन् महर्षिणा उच्यते यत् यथा बन्ध्या स्त्री पुत्रोत्पादने समर्था न जायते, तथैव गुरुसेवाम् अन्तरा लब्ध्वा विद्या न फलवतीति। अतः अन्तेवासिना गुरुसेवापूर्वकम् अध्ययनं विधेयम्। अस्तु महोदय, अन्ते अहम् एतत् ज्ञातुमिच्छामि यत् को लाभः वेदाध्ययनेन इत्युक्ते यदि कोऽपि छात्रः वेदाध्ययनं करोति तर्हि सः अग्रे गत्वा कस्मिन् क्षेत्रे जीविकार्जनं कर्तुं प्रभवति। प्रश्नश्चाशौ अत्यन्तं समुचितः। यतोहि सर्वे धनम् अर्जितुं वाञ्छन्ति, सरलतया जीवितुमिच्छन्ति। उच्यते च अर्थकरी विद्या अपेक्षिता इति। वेदश्च सर्वप्राचीनग्रन्थः। वेदे च पूर्णतया आधुनिकविज्ञानम् अपि विद्यते। उपवेदेषु अन्यतमः आयुर्वेदः, यश्च वैज्ञानिकैश्च स्वीकृत एव। वेदेषु समग्रस्य जगतः स्थितिः वर्णिता लभ्यते। वेदस्तावत् दर्शनं किंवा दर्शनमूलम्, यत्र साहित्य संगीत युद्ध कौशल चिकित्सा गणितान्तरिक्ष विज्ञानानि समाहितानि। एतावता वेदाध्ययनतः परमलाभः नास्त्यत्र काचित् संशीतिः। अत्रैव भवता या जीविका विषयिणी विचिकित्सा उद्भाविता, तत्र उच्यते यत् पुरा वेदांगादि शास्त्राध्यापकः उपाध्यायत्वेन व्यवह्रियते स्म। तत्र निःशुल्कतया अध्यापनं विधीयते स्म। परम् अध्ययनानन्तरं दीयमानं दक्षिणादिकम् उपाध्यायैः सहर्षं स्वीक्रियते स्म। वर्तमानकालश्च परिलक्ष्य उच्यते चेत् वेदाध्ययनानन्तरं गुरुकुलविद्यालय महाविद्यालय विश्वविद्यालयेषु वेदाध्ययनावसराः लभ्यन्ते। अन्ते इदम् एव वाच्यं यद् वेदो हि अस्माकं गतिः, वेदोऽखिलो धर्ममूलम् इति। श्रियःकान्ताय कल्याणनिधये हृदयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्। अस्तु विद्वद्वरेण्य, भवते अस्मै बहुमूल्य समयदानाय अहं पुनीत त्रिपाठी आकाशवाणी पक्षतः धन्यवाद वचांसि प्रकटयामि। धन्यवादः। अतिशोभनं पुनीतवर्य, भवता अत्युपकारकाः प्रश्नाः पृष्टाः, विदुषा च अतीव रोचकतया ते प्रश्नाः समुत्तरिताः। श्रद्धेयाः संस्कृतस्नेहासिक्ताः श्रोतारः, अग्रिमेऽस्मिन् संस्कृतदिग्दर्शनाख्ये उपक्रमे श्रीपुरुषोत्तमशर्ममहोदयः समुपस्थितः अस्ति। संस्कृतजगति जायमानानां सूचना वार्तादीनां च सङ्कलनमादाय स्वागतं पुरुषोत्तमस्य।
केन्द्रीय संस्कृत विश्वविद्यालयस्य संस्कृतभारत्याः सत्यवती महाविद्यालयस्य च संयुक्त तत्त्वावधाने 3 दिवसीयम् अन्ताराष्ट्रिय संस्कृत विदुषी सम्मेलनम् आयोजयिष्यते। नवम्बर मासस्य 15 दिने सम्मेलनस्य उद्घाटनं भविष्यति। डॉक्टर हरि सिंह गौर केन्द्रीय विश्वविद्यालयस्य संस्कृत विभागेन महर्षि सान्दीपनि राष्ट्रिय वेदविद्या प्रतिष्ठानेन च 3 दिवसीया अखिल भारतीय वैदिक संगोष्ठी आयोजयिष्यते। अस्य मासस्य 12 दिने एषा संगोष्ठी आरप्स्यते। श्री कालीचरण पौराणिक पद्मावती निधिना केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ च उत्तर प्रदेश संस्कृत संस्थानस्य सहयोगेन ऐषमः व्यास समारोहः समायोज्यते। अयं कार्यक्रमः नवम्बर मासस्य 3 दिनात् 9 दिनं यावत् मेरठ नगरस्थे चौधरी चरण सिंह विश्वविद्यालये अनुवर्तते। अत्युत्तमा प्रस्तुतिः हार्दाः साधुवादाः पुरुषोत्तमाय प्रददन् अहम् अग्रे चलामि बालवल्लरीं प्रति। प्रायशः उत्तमस्मृतियुताः श्रोतारः विज्ञाः स्युः यत् बालवल्लर्याः नियमितप्राया प्रस्तोत्री अस्ति भगिनी साधना शर्मा। अद्यापि कार्यक्रमस्य प्रकरणमिदं प्रस्तौति डॉक्टर साधना शर्मा। बालः अद्य अक्षयनवमी। अद्य आमलकस्य पूजनं भवति। आमलकं जानामि, तुभ्यं न रोचते। वस्तुतः मह्यमपि न रोचते। अद्य अहम् आयुर्वेदे लिखितम् अस्य गुणं श्रावयामि। कषायं कटुतिक्ताम्लं स्वादु चामलकं हिमं रसं त्रिदोषहृद्वृष्यं ज्वरग्निं च रसायनं हन्ति वातं तदाम्लत्वात् पित्तं माधुर्यशैत्यकः कफं रुक्षकषायत्वात् फलं धात्र्यास्त्रिदोषजित् न केवलं दीर्घमिहायुरश्नुते रसायनं यो विधिवत् निषेवते गतिं सदेवर्षि निषेवितां शुभां प्रपद्यते ब्रह्म तथेति चाक्षयम्। अस्य सेवनेन अस्माकं शरीरम् अक्षयं प्राप्नोति। भवत्यः अक्षयनवमी पर्वणः शुभकामनाः। बहुशोभनम्। शोभनैषः प्रसङ्गः श्रावितः बालश्रोतृभ्यः साधनया। साधुवादाश्च तस्यै। नैकभाषाभाषिणः अस्मच्छ्रोतारः विजानन्तः स्युः यत् कार्यक्रमस्यास्य अन्तिमे चरणे वयं शृण्मः एक भारत श्रेष्ठ भारतेति चरणे श्रीमत्या मुदिता वेतालवर्यया कानिचन संस्कृतवाक्यानि तेषां वाक्यानाम् अन्यासु भाषासु च अनुवादवाचांसि अपि। प्रथमं वाक्यमस्ति भारतस्य उत्तर-पूर्व-दिशायां बिहार राज्यमस्ति। पहला वाक्य है भारत के उत्तर-पूर्व दिशा में बिहार राज्य है। भोजपुरी में भारत के उत्तर-पूर्व दिशा में बिहार राज्य है। द्वितीयं वाक्यमस्ति बिहारस्य प्रसिद्धोत्सवः अस्ति छठ पर्व। दूसरा वाक्य है बिहार का प्रसिद्ध त्योहार है छठ पूजा। भोजपुरी में बिहार में छठ सबसे बड़का पर्व है। तृतीयं वाक्यमस्ति छठ पर्व दीपावल्याः 6 दिवसानन्तरं परिपाल्यते। तीसरा वाक्य है छठ पूजा दीपावली के 6 दिन बाद मनाई जाती है। भोजपुरी में छठ पर्व दिवाली के 6 दिन बाद मनावल जाला। चतुर्थं वाक्यमस्ति छठ पर्वणि जनाः सूर्योपासनां कुर्वन्ति। चौथा वाक्य है छठ पूजा में लोग सूर्य की उपासना करते हैं। भोजपुरी में छठ पर्व में लोग सूरज भगवान के पूजा करेला। पंचमं वाक्यमस्ति अधुना पर्वेदम आभारतम परिपाल्यते। पांचवा वाक्य है अब यह पर्व पूरे भारत में मनाया जाता है। भोजपुरी में आजकल ई पर्व सारा भारत में मनावल जाता। धन्यवादाः। धन्यवादाः भगिन्यै मुदितायै। प्रियाः सुधयः श्रोतारः, कार्यक्रमस्यावसाने अस्याः वाचिकपत्रिकायाः परिष्काराय भवतां प्रतिक्रियाः अस्मभ्यं साहाय्यभाजनानि भवन्ति। अत एव भवन्तः कार्यक्रमसम्बद्धाः स्वीयप्रतिक्रियाः ईमेल माध्यमेन nsdsanskrit@gmail.com इत्यत्र प्रेषणाय प्रार्थ्यन्ते।
प्रयाणाय च सम्प्रति अनुज्ञापयन्तु भवन्तः अग्रिमे सप्ताहे नवमेकं रञ्जकं च अङ्कमादाय यथासमयं पुनर्मिलामः। तावद् भवतु शुभं मङ्गलं च।